श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे षट्सप्ततितमः सर्गः। शम्बूकवधः। तस्य तद्वचनं श्रुत्वा रामस्याक्लिष्टकर्मणः अवाक्शिरास्तथा भूत्वा वाक्यमेतदुवाचः। शूद्रयोन्यां प्रसूतोऽस्मि शम्बूको नाम नामतः दैवत्वं प्रार्थये राम सशरीरो महायशः। न मिथ्याहं वदे राम देवलोकजिगीषया शूद्रं मां विद्धि काकुत्स्थ तप उग्रं समास्थितम्। भाषतस्तस्य शूद्रस्य खड्गं सुरुचिरप्रभं निष्कृष्य कोशाद्विमलं शिरः चिच्छेदराघवः। तस्मिन् शूद्रे हते देवाः सेन्द्राः साग्निपुरोगमाः साधु साध्विति काकुत्स्थं प्रशशंसुर्मुहुर्मुहुः। पुष्पवृष्टिर्महत्यासीत् दिव्यानां सुसुगन्धिनां पुष्पाणां वायुमुक्तानां सर्वतः प्रपपातः। सुप्रीताश्चाब्रुवन् रामं देवाः सत्यपराक्रमं सुरकार्यमिदं सौम्य सुकृतं ते महामते। गृहाण च वरं सौम्य यत्त्वमिच्छस्यरिन्दम स्वर्गभाक् न हि शूद्रोऽयं त्वत्कृते रघुनन्दन। देवानां भाषितं श्रुत्वा राघवः सुसमाहितः उवाच प्राञ्जलिर्वाक्यं सहस्राक्षं पुरन्दरम्। यदि देवाः प्रसन्ना मे द्विजपुत्रः सजीवतो दिशन्तु वरमेतन्मे ईप्सितं परमं मम। ममापचाराद्यातोऽसौ ब्राह्मणस्यैकपुत्रकः अप्राप्तकालः कालेन नीतो वैवस्वतक्षयम्। तं जीवयत भद्रं वः नानृतं कर्तुमर्हथ द्विजस्य संश्रुतोऽर्थो मे जीवयिष्यामि ते सुतम्। राघवस्य तु तद्वाक्यं श्रुत्वा विबुधसत्तमाः प्रत्योचो राघवं प्रीताः देवाः प्रीतिसमन्वितम्। निर्वृतो भव काकुत्स्थ सोऽस्मिन्नहनि बालकः जीवितं प्राप्तवान् भूयः समेतश्चापि बन्धुभिः। यस्मिन् मुहूर्ते काकुत्स्थ शूद्रोऽयं विनिपातितः तस्मिन् मुहूर्ते बालोऽसौ जीवेन समयुज्यत। स्वस्ति प्राप्नुहि भद्रन्ते साधुयामनरषभ अगस्त्यस्याश्रमपदं द्रष्टुम् इच्छाम राघव।
तस्य दीक्षा समाप्ता हि ब्रह्मर्षेः सुमहाद्युतेः 12 हि गतं वर्षं जलशय्यां समासतः काकुत्स्थ तद्गमिष्यामः मुनिं समभिनन्दितुं त्वं चाप्यागच्छ भद्रन्ते द्रष्टुं तं ऋषिसत्तमम् स तथेति प्रतिज्ञाय देवानां रघुनन्दनः आरुरोह विमानं तं पुष्पकं हेमभूषितम् ततो देवाः प्रयातास्ते विमानैर्बहुविस्तरैः रामोऽप्यनुजगामाशु कुम्भयोनेस्तपोवनम् दृष्ट्वा तु देवान् सम्प्राप्तान् अगस्त्यः तपसां निधिः अर्चयामास धर्मात्मा सर्वांस्तान् अविशेषतः प्रतिगृह्य ततः पूजां सम्पूज्य च महामुनिं जग्मुस्ते 13 हृष्टाः नाकपृष्ठं सहानुगैः गतेषु तेषु काकुत्स्थः पुष्पकादवरुह्य च ततोऽभिवादयामास ह्यगस्त्यं ऋषिसत्तमम् सोऽभिवाद्य महात्मानं ज्वलन्तमिव तेजसा आतिथ्यं परमं प्राप्य निशसादनराधिपः तमुवाच महातेजाः कुम्भयोनिर्महातपाः स्वागतं ते नरश्रेष्ठ दिष्ट्या प्राप्तोऽसि राघव त्वं मे बहुमतो राम गुणैर्बहुभिरुत्तमैः अतिथिः पूजनीयश्च मम नित्यं हृदि स्थितः सुराहि कथयन्ति त्वाम् आगतं शूद्रघातिनं ब्राह्मणस्य तु धर्मेण त्वया जीवापितः सुतः उष्यतां चेह रजनी सकाशे मम राघव प्रभाते पुष्पकेण त्वं गन्तासि पुरमेव हि त्वं हि नारायणः श्रीमान् त्वयि सर्वं प्रतिष्ठितं त्वं प्रभुः सर्वभूतानां पुरुषस्त्वं सनातनः इदं चाभरणं सौम्य निर्मितं विश्वकर्मणा दिव्यं दिव्येन वपुषा दीप्यमानं स्वतेजसा प्रतिगृह्णीष्व काकुत्स्थ मत्प्रियं कुरु राघव दत्तस्य हि पुनर्दाने सुमहत् फलमुच्यते भरणे हि भवान् शक्तः सेन्द्राणां मरुतामपि त्वं हि शक्तस्तारयितुं सेन्द्रानपि दिवौकसः तस्मात् प्रदास्ये विधिवत् तत्प्रतीच्छ नराधिपा दिव्यम् आभरणं चित्रं प्रदीप्तमिव भास्करम् अथोवाच महात्मानं इक्ष्वाकूणां महारथः रामो मतिमतां श्रेष्ठः क्षत्रधर्मम् अनुस्मरन् प्रतिग्रहोऽयं भगवन्
ब्राह्मणस्याविगर्हितः गृह्णीयां क्षत्रियोऽहं वै कथं ब्राह्मणपुङ्गवा। ब्राह्मणेन विशेषेण दत्तं तद्वक्तुमर्हसि। एवमुक्तस्तु रामेण प्रत्युवाच महान् ऋषिः। आसन् कृतयुगे राम ब्रह्मभूते पुरायुगे अपार्थिवाः प्रजाः सर्वाः सुराणां तु शतक्रतुः। ताः प्रजा देवदेवेशं राजार्थं समुपाद्रवन् सुराणां स्थापितो राजा त्वया देवा शतक्रतुः। प्रयच्छनो हि लोकेश पार्थिवं नरपुङ्गवं तस्मै पूजां प्रयुञ्जानां धूतपापाश्चरेमहि। न वसामो विना राज्ञा येष नो निश्चयः परः। प्रजानां वचनं श्रुत्वा निश्चयित्वार्थमुत्तमम्। ततो ब्रह्मासुरश्रेष्ठः लोकपालान् सवासवान् समाहूयाब्रवीत् सर्वान् तेजोभागान् प्रयच्छता। ततो ददुर्लोकपालाः सर्वे भागान् स्वतेजसः। अक्षुपच्च ततो ब्रह्मा यतो जातः क्षुपो नृपः। तं ब्रह्मा लोकपालानां सहांशैः समयोजयत्। ततो ददौ नृपं तासां प्रजानाम् ईश्वरं क्षुपम्। तत्रैन्द्रेण च भागेन महीम् आज्ञापयन् नृपः। वारुणेन तु भागेन वपुः पुष्यति राघव। कौबेरेण तु भागेन वित्तम् आसां ददौ तदा। यस्तु याम्यो भवद्भागः तेन शास्ति स्म स प्रजाः। तत्रैन्द्रेण नरश्रेष्ठ भागेन रघुनन्दन प्रतिगृह्णीष्व भद्रन्ते तारणार्थं मम प्रभो। तस्य तद्वचनं श्रुत्वा ऋषेः परमधार्मिकम् तद्रामः प्रतिजग्राह मुनेराभरणं वरम्। प्रतिगृह्य ततो रामः तदाभरणमुत्तमम्। आगमं तस्य दीप्तस्य प्रष्टुमेवोपचक्रमे। अत्यद्भुतमिदं दिव्यं वपुषा युक्तमुत्तमं। कथं भगवता प्राप्तं कुतो वा केन वा हृतम्। कुतूहलतया ब्रह्मन् पृच्छामि त्वां महायशः। आश्चर्याणां बहूनां हि निधिः परमको भवान्। एवं ब्रुवति काकुत्स्थे मुनिर्वाक्यमथाब्रवीत्। शृणु राम यथा वृत्तं पुरा त्रेतायुगे युगे। रमणीयप्रदेशेऽस्मिन् वने यद्दृष्टवानहम्।
आश्चर्यं मे महाबाहो दानमाश्रित्य केवलम् इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये उत्तरकाण्डे 670तमः सर्गः।